उच्छिष्ट गणपति स्तोत्रम्। देव्युवाच नमामि देवं सकलार्धदं तं सुवर्णवर्णं भुजगोपवीतम् गजाननं भास्करमेकदन्तं लम्बोदरं वारिभावसनं च केयूरिनं हरिकिरीटजुष्टं चतुर्भुजं पाशवराभयाणि श्रुणिं च हस्तं गणपतिं त्रिनेत्रं सचामरश्रीयुगलेन युक्तम् षडक्षरात्मनमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यम् स्तम्भे रमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाक्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चति यः खण्डश्रुताम्भोभिरनन्युत्तुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयम् भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणापोऽवतार्णा पितुर्जटाजुटतटैः सदैव भगीरथी तत्र कुतूहलेन विहर्तुकामः स महीद्रपुत्र्या निवारितः पातु सदा गजास्यै लम्बोदरो देवकुमारसंज्ञैः क्रीडान् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः स पायात् आगत्यैयोश्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तश्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नं तु गुञ्जद्भ्रुमरावलिं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गज्जास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजायन हस्तिमुखः स पायात् स्तम्भे रमास्यं गसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भम् कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तम् स भीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलावनानोऽस्तु सिञ्चामणागं शिशुभावमाप्तं केनापि सत्कारणतो दरिद्र्यायम् वक्तारमाद्यं नियमादिकारणं लोकैकवन्द्यं प्रणमामि विघ्नम्
आलिङ्गितं चारुरुचा मृगाक्षया सम्भोगलोलं मदविह्वाणाङ्गम् विघ्नघविध्वंसनसक्तमेकं नमामि कान्तं विरदाननं तम् हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरार्भक्तजनांश्च सर्वान् स पातु तथ्यासु सदा गजास्यः द्वैपायनोक्तानि स निश्चयेन स्वधन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभविन्दमौलिस्तपोभिरुद्घ्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपति प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्देरभिष्टवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यामदत्सतीनाम् सर्वेश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमासौ स पायात् इमां स्तुतिं या पठति ह भक्त्यै समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तम् दारिद्र्यसङ्घं स विधारयेनः इति श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रं समाप्तम् ఉచ్చిష్ట గణపతి స్తోత్ర పారాయణం చేయడం వల్ల విద్య, సిరి, విజయం, సంతానం మరియు కోరికలు నెరవేరుతాయని నమ్మకం. ఇది తాంత్రిక గణపతి రూపం కాబట్టి భక్తులు తమ కోరికలు నెరవేరడానికి, కష్టాల నుండి బయటపడేయడానికి మరియు జీవితంలో విజయం సాధించడానికి ఈ స్తోత్రం పఠిస్తూ ఉంటారు.